शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुम् अपि। अतः स्वामाराध्या हरिहर विरञ्चादिभिः अपि प्रणन्तुं स्तोतुं वा कथं कृत पुण्य प्रभवति। तनीयांसं पांसुं तव चरणपङ्केरुहभवम् विरिञ्चे सञ्चिन्वन् विरचयति लोकान् विकलान्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुद्यैनं भजति भसितोद्धूलन विधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबक मकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रासुर रिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवगणः त्वमेका नैवासि प्रकटित वराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणम्। हरिस्त्वामाराध्य प्रणतजन सौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभम् अनयत्। स्मरोऽपि त्वां नत्वा रति नयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलय मरुदायोधनरथः तथाप्येकः सर्वं हिमगिरिसुतेः कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणतकाञ्ची दामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं
श्रेणीमपि दधाना करतले पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवन वति चिन्तामणि गृहे। शिवाकारे मञ्चे परम शिवपर्यङ्कमनिलयां भजन्ते त्वां धन्याः कतिचन चिदानन्दलहरी। महीमूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतम् आकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसि। सुधाधारा सारैश्चरण युगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसा। अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः त्रयश्चत्वारिंशत् वसुदल कलाश्च त्रिवलय त्रिरेखाभिः सार्धं तव भवनकोणाः परिणता। त्वदीयं सौन्दर्यं तुहिन गिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकोत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवी। नरं वर्षीयांसं नयन विरसं नर्मसुजडं तवापाङ्गाल्लोके पतितमनु धावन्ति शतशः। गलद्वेणी बन्धाः कुचकलश विस्त्रस्तसिचया हठात् त्रुटयत् काञ्चो विगलितदुकूलायुवतयः। क्षितौ षट्पञ्चाशद् समधिकपञ्चाशत् उदके हुताशे द्वाषष्टिश्चतुरधिक पञ्चाशदनिले।
द्विविद्धिः षट्त्रिंशन्मनसि च चतुःषष्टिरिति मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम्। शरज्योत्सना शुभ्रा शशियुतजटाजूटमुकुटा वरत्रासत्राणस्फटिक घटिका पुस्तककरा सकृन्नत्वानतां कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरीणा भणितयः। कवीन्द्राणां चेतः कमलवनबालात्परुचिं भजन्ते ये सन्तः कतिचिद्नृणामेव भवति। विरिञ्चि प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिवाग्भिर्विदधति सतां मां रञ्जन्मयी। कविवर चित्त कमल वन को नित बाल सूर्य की कांति समान अरुण स्वरूपा तुमको कोई जो कवि भजते हैं मतिमान। सरस्वती की परम नवीना मधु श्रृंगार लहरी गंभीर वाणी से मनरंजन करते संतत सुजनों का वे धीर। सावित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिर्वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिसुभगैरुचिभिः वर्चोभिर्वाग्देवी वदन कमलामोद मधुरैः। तनुच्छायाभिस्ते तरुण तरणि श्रीधरणिभिः दिवं सर्वामुर्वीमरुणिं निमग्नां स्मरति यः भवन्त्यस्य त्रस्यद्वन हरिणशालीन नयनाः सहोर्वश्याः कति कति न गीर्वाण गणिकाः। मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हताराध्यायेद्यो हरमहिषि ते मन्मथ कलाम्। स सद्यः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रवीन्दोस्तनयुगाम्। किरन्ति मङ्गेभ्यः किरण निकुरम्बामृतरसम् हृदि त्वामाधत्ते हिमकर शिलामूर्तिमैव यः स
सर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरपृष्ठं दृष्ट्या सुखयति सुधाधारशिरया। तदिल्लेखा तन्वीं तपन शशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलाम् महापद्माटव्यां मृदुतमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरी। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणामिति स्तोतुं वाञ्छन् कथयति भवान् त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुट मुकुट नीराजित पदाम्। त्वया हित्वा वामं वपुर्परितृप्तेन मनसा शरीरार्धं शम्भोर्परमपि शङ्के हृतमभूत्। यदेतत्त्वद्रूपं सकलं अरुणाभत्रिनयनं कुचाभ्यामानम्रं कुटिलशशि चूडालमुकुटम्। जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशः स्थिरयति। सदा पूर्वः सर्वं तददमनुगृह्णाति च शिव स्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः। त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोया विरचिता। तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हि ते शश्वन्मुकुलितकरोत्तं समुकुटाः। विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिम्। विनाशं कीनाशो भजति धनदो याति निधनम्। वितन्द्री माहेन्द्री विततिरपि सम्मीलति दृशाम्। महासंहारे अस्मिन् विहरति सति त्वत्पतिरसौ। जपो जल्पः शिल्पं सकलम् अपि मुद्राविरचनम्। गतिः प्रादक्षिण्यम् भ्रमणम् अशनाद्याहुतिः विधिः। प्रणामः संवेशः
सुखम् अखिलम् आत्मार्पणदशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम्। सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विधि शतमखाद्यादिविशदः। करालं यत्क्ष्वेलं कवलित वतः कालकलना न शम्भोस्तनमूलं तव जननि ताटङ्कमहिमा। किरीटं वैरिञ्चं परिहर पुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारमुकुटम्। प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते। स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः। किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवर्ताग्निर्विरचयति नीराजन विधिम्। चतुःषष्ट्या तन्त्रैः सकलं मति सन्धाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसव परतन्त्रैः पशुपतिः। पुनस्त्वन्निर्बन्धादखिल पुरुषार्थक घटना स्वतन्त्रं ते तन्त्रं क्षिति तलमवातीतरदिदम्। शिवः शक्तिः कामः क्षितिरथ रविः शीतकिरणः स्मरोहंसः शक्रस्तदनु च परामारहरयः। अमीहिल्लेखाभिस्ते श्रीभिर्वसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवता। स्मरं योनिं लक्ष्मीं त्रिदयमिदमादौ तव मनोर्निधायैके नित्ये निर्वधि महाभोगरसिकाः भजन्ते त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः। शिवाग्नौ जुह्वन्तः सुरभिघृत धाराहुते शतैः। शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति भवात्मानमनघम्। अतः शेषः शेषित्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरस परानन्दपरयोः।
मनस्त्वं व्योम त्वं मरुदपि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायाम नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिव युवति भावेन बिभ्रिषे। तवाज्ञाचक्रस्थं तपन शशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वे परचिता यमाराध्यन् भक्त्या रविशशिशुचीनां विषये निरालोके लोके निवसति भालोकभुवने। विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणिं विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति। समुन्मीलत् संवित्कमलमकरन्दैकरसेकम् भजे हंसद्वन्द्वं किमपि महतां मानसचरम् यदा लापादष्टादश गुणितविद्या परिणतिः यदा दत्ते दोषा गुणम् अखिलम् अद्भ्यः पयैव। तव स्वाधिष्ठाने हुत वहमधिष्ठाय निरतम् तमीडे संवर्तं जननी महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राय दृष्टिः शिशिरम् उपचारं रचयति। तडिद्वन्तं शक्त्या तिमिरपरपन्थी स्फुरणया स्फुरन्नानारत्नाभरण परिणध्येन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिर तप्तं त्रिभुवनम्। तवाधारे मूले सह समययालास्य परया नवात्मानं मन्ये नवरसमहा ताण्डवनटम् उभाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया स नाथाभ्यां जज्ञे जनक जननी मज्जगदिदम्। गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हेमं हिमगिरिसुते कीर्तयति यः सानीडे अच्छायाच्छुरणशबलं चन्द्रशकलं धनुः शौनासीरम् किमिति न निबध्नाति धिषणा।
तनोतु ध्वान्तम् नस्तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बं तव शिवे। यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमथनवाटी विटपिना। वहन्ति सिन्दूरं प्रबलकबरी भारतिमिर द्विषां वृन्दैर्बन्दीकृतामिव नवीनार्ककिरणम्। तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमान्तसरणिः। अरालैः स्वभाव्यादले कलभसश्रीभिरलकैः परितं ते वक्त्रं परिहसति पङ्केरुह रुचिम्। दरस्मेरे यस्मिन् दशन रुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ते स्मर दहनचक्षुर्मधुलिहः। ललाटं लावण्य द्युतिविमलम् आभाते तवय। द्वितीयं तन्मन्ये मुकुट घटितं चन्द्रशकलम्। विपर्यास न्यासादुभयम् अपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराकाहिमकरः। भ्रुवौ भुग्ने किञ्चिद् भुवनं भयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम्। धनुर्मन्ये सव्येतर करगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे। अहः सूते सव्यं तव नयनम् अकात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया। तृतीया ते दृष्टिर्धरा दलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरी। विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका। अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरण योग्या विजयते। कवीनां सन्दर्भस्तबक मकरन्दैकरसिकम् कटाक्ष व्याक्षेप भ्रमर कलभौ कर्णयुगलम्। अमुञ्चन्तौ दृष्ट्वा
तव नवरसास्वाद तरला वसूया संसर्गादलिक नयनं किञ्चिदरुणम्। शिवे शृङ्गाराद्रा तदितर्जने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हरादिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननी दृष्टिः सकरुणा। गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि दधति पुराम्भेतुश्चित्त प्रशमरसविद्रावण फले इमे नेत्रे गोत्राधरपति कुलोत्तंसकलिके तवा कर्णाकृष्ट स्मर शरविलासं कलयतः। विभक्त त्रैवर्ण्यं व्यतिकरित नीलाञ्जनतया विभाति त्वन्नेत्र त्रिदयमिदम् ईशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरताम् रजः सत्त्वं विभक्तम् इति गुणानां त्रयमिव। पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैररुण धवल श्याम रुचिभिः नदः शोणो गंगा तपन तनयेति ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि संभेदमनघे। निमेषोन्मेषाभ्यां प्रलयम् उदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषाज्जातं जगदिदं शेषं प्रलयतः परित्रातुं शङ्के परिहृत निमेषास्तव दृशः। तवापर्णे कर्णे जप नयन पैशून्यचकिताः निलीयन्ते तोये नियतं वनिमेषाः शफरिकाः इयं च श्रीर्बद्धच्छदपुटक वाटं कुवलयं जहाति प्रत्यूषे निशिच विघटय प्रविशति। तृषाद्राघीयस्या दरदलित नीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति
नाचते हानिर्यता वने वा हर्म्ये वा समकर निपातो हिमकरः। अरालं ते पालियुगलमगराजन्यतनये न केशामाधत्ते कुसुमशर कोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिष्णा। स्फुरद्गण्डाभोग प्रतिफलित ताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम्। यमारुह्य द्रुह्य त्वनि रथमर्केन्दुचरणम् महावीरो मारः प्रमथ पतये सज्जतवते। सरस्वत्याः सूक्तिरमृतलहरी कौशलहरिः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलित शिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्टैव ते। असौ नासा वंशस्तु हिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहन्नन्तर्मुक्ताः शिशिरतरनिःश्वासघटिताः समृद्धया यत्तासां बहिरपि च मुक्ता मणिधरः। प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता। न बिम्बं तद्बिम्ब प्रतिफलं रागादरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कलया। स्मितज्योत्स्नाजालं तव वदन चन्द्रस्य पिबतां चकोराणामासीदति रसतया चञ्चुजडिमा। अतस्ते शीतांशोरमृत लहरीमम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया।
विश्रान्तम् पत्युर्गुणगण कथामृडन जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा यदग्रासीनायाः स्फटिक दृशदच्छविमयी सरस्वत्या मूर्तेः परिणमति माणिक्यं वपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलाः विलीयन्ते मातस्तव वदन ताम्बूलकबलाः विपञ्चाङ्गायन्ति विविधम् अपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधु वचने तदीयैर्माधुर्यैरपलपित तन्त्रीकलारवां निजां वीणा वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधर पानाकुलतया करग्राह्यं शम्भोर्मुख मुकुरवृन्तं गिरिसुते कथं कारं ब्रूमस्तव चिबुकमौपम्यरहितम् भुजाश्लेषान् नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमल नालश्रियं नियम् स्वतः श्वेता कालागरु बहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तिस्रो गतिगमक गीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविध मधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियम सीमा निवते मृणाली मृद्वीना
अम्भुजलतानां चतस्रिणाम् चतुर्भिः सौन्दर्यम् सरसिजभवः स्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णां शीर्षाणां सममभय हस्तार्पण धिया नखानाम् उद्योतैर्नवनलिन रागं विहसता कराणां ते कान्तिं कथय कथयामः कथं मुमे कयाचिद्वा साम्यं भजतु कलयाहन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षारुणदलम् समं देवी स्कन्दद्विपं वदन पीतं स्तनयुगम् तवेदं नः खेदं हरतु सततं प्रस्नुतमुखम् यदा लोक्या शङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमुते वक्षोजावमृतरस माणिक्यकलशौ नासन्देह स्पन्दो नगपति पताके मनसि नः पिबन्तौ तौ यस्माद्विदित वधूसङ्गमरसौ कुमारावद्यापि द्विरदवदन क्रौञ्चदलनौ पहत्यम्ब स्तम्भे रमदनुज कुम्भ प्रकृतिभिः समारब्धां मुक्ता मणिभिरमलां हारलतिकाम् कुचा भोगो बिम्बाधर रुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुर दमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविड शिशुरास्वाद्य तव कवीनां प्रौढानां
जनिकमनीयः कवयिता। हर क्रोध ज्वालावलिभिरवलीढेन वपुषा गभीरे ते नाभिसरसे कृतसंगो मनसिजः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननी रोमावलीरिते। यदेतत्कालिन्दी तनुतर तरंगाकृति शिवे कृशे मध्ये किंचित् जननी तव तद्भाति सुधियाम् विमर्दादन्यो अन्यं कुच कलशयोरन्तर्गतं तनुभूतं व्योम प्रविश दिवनाभिं कुहरिणी। स्थिरो गंगावर्तः स्तनमुकुलरोमावलीलता निजावालं कुण्डं कुसुम शरतेजो हुत भुजः रते लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिश नयनानां विजयते। निसर्ग क्षीणस्य स्तनतटभरेण क्लमञ्जुषो नमन्मूर्ते नाभौ वलिषु च शनैस्त्रुटयतेव चिरं ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्था सेम्नो भवतु कुशलं शैलतनये। कुचौ सद्यः सिद्ध्यतटघटित कूर्पासभिदुरौ कपन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति बलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवलीवल्लिभिरिव गुरुत्वं विस्तारं क्षितिवर्गतिः पार्वती निजात् नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्ब
प्राग्भारः स्थगयति लघुत्वं नयति च। करीन्द्राणां शुण्डान् कनककदली काण्डपटली उभाभ्यामुरुभ्याम् उभयमपि निर्जित्य भवति। सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विजिज्ञे जानुभ्यां विबुधकरी कुम्भद्वयमपि। पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो माढमकृत्। यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्यानः सुरमुकुट शाणैकनिशिताः। श्रुतीना मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ। ययोः पाद्यं पाथः पशुपति जटाजूटतटिनी ययोर्लाक्षा लक्ष्मीररुण हरि चूड़ामणि रुचिः। नमो वाकं ब्रूमो नयन रमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिर सालतकवते। असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकं केलितरवे। मृषा कृत्वा गोत्रस्खलनमथ वैलक्षणमितं ललाटे भरतारं चरणकमले ताडयति ते। चिरादन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा। हिमानि हन्तव्यं हिमगिरि निवासैकचतुरौ निशायां निद्राणं निशिचरं भागे
च विशदौ वरं लक्ष्मीपात्रं श्रियमते सृजन्तौ समयिना सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम्। पदं ते कान्तिना प्रपदमपदं देवि विपदा कथं नीतं सद्भिः कठिनकमठी खरपरतुला कथं चेत् बाहुभ्यामुपयमन काले पुरभिदा यदादायन्यस्तं दृशति दयमानेन मनसा। नखैर्नाकस्त्रीणां करकमल संकोचशशिभिः तरुणां दिव्यानां हसतैव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददता दरिद्रेभ्यो भद्रां श्रियमनिशं मह्नाय ददतौ। ददाने दीनेभ्यः श्रियमनिशं आशानुसदृशी अमन्दं सौन्दर्यप्रकर मकरन्दं विकीरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणता। पदन्यास क्रीडा परिचयम् इवारब्धुमनसा चरन्तस्ते खेलं भवनकलहंसा न जहते स्वविक्षेपे शिक्षाम् सुभगमणिमञ्जीररणित छलादाचक्षाणं चरणकमलं चारुरचितम्। गतास्ते मञ्चत्वं द्रोहिण हरि रुद्रेश्वर भृतः शिवः स्वच्छच्छाया घटित कपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम्। अरालाकेशेषु
प्रकृति सरला मंदहसिते शिरीषाभा गात्रे दृशदिव कठोरा कुचतटे भृशं तन्वी मध्ये पृथुरपि वरारोह विषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा। कलङ्कः कस्तूरी रजनीकरबिम्बं जलमयम् कलाभिः कर्पूरैर्मरकत करण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिड्यते नूनं तव कृते। पुरारान्तेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानां सुलभा तथा हेते नीताः शतमखमुखाः सिद्धिमतुला तव द्वारोपान्त स्थितिभिरणिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनाम चरमे कुचाभ्यामासङ्गः कुरबक तरोरप्यसुलभः गिरा माहुर्देवीं द्रोहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनया तुर्या कापि त्वमधुरधिगम निस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरण निर्णेजन जलम् प्रकृत्या मूकानामपि च कविता कारणतया यदा धत्ते वाणी मुखकमलताम्बूलरसता
सरस्वत्या लक्ष्म्या विधिहरिसपत्न्यो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेशः क्षपित पशुपाश व्यतिकरः परब्रह्माभिख्यं रसयति रसं त्वद्भजेतवान्। प्रदीपज्वालाभिर्दिवसकर नीराजन विधिः सुधासूनोश्चन्द्रोपल जललवैरर्घ्यघटना स्वकीयैरम्भोभिः सलिलनिधि साहित्यकरणं त्वदीयाभिरवाग्भिर्मम जननी वाचां स्तुतिरियम्।